श्रीगणेशाय नमः। ॐ श्रीविष्णवे नमः। अथ नारायणहृदयस्तोत्रम्। ॐ नारायणः परं ज्योतिरात्मा नारायणः परः, नारायणः परं ब्रह्म नारायण नमोस्तुते। नारायणः परो देवो धाता नारायणः परः, नारायणः परो धाता नारायण नमोस्तुते। नारायणः परं धाम ध्यानं नारायणः परः, नारायण परो धर्मो नारायण नमोस्तुते। नारायणः परो देवो विद्या नारायणः परः, विश्वं नारायणः साक्षान् नारायण नमोस्तुते। नारायणात् विधिर्जातो जातो नारायणाद् भवः, जातो नारायणादिन्द्रो नारायण नमोस्तुते। रविर्नारायणः तेजः चन्द्रो नारायणो महः, वह्निर्नारायणः साक्षात् नारायण नमोस्तुते। नारायण उपास्यः स्यात् गुरुर्नारायणः परः, नारायणः परो बोधो नारायण नमोस्तुते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं, हरिर्नारायणः शुद्धिर्नारायण नमोस्तुते। निगमावेदितानन्त कल्याण गुणवारिधे नारायण नमस्तेस्तु नरकार्णवतारक। जन्म मृत्यु जरा व्याधि पारतन्त्र्याधिभिः सदा दोषैर्स्पृष्टरूपाय नारायण नमोस्तुते। वेदशास्त्रार्थ विज्ञान साध्य भक्तेकगोचर नारायण नमस्तेस्तु मामुद्धर भवार्णवात्। नित्यानंद महोदार परात्पर जगतपते नारायण नमस्तेस्तु मोक्ष साम्राज्यदायिने। आब्रह्म स्तंभ पर्यंत मखिलात्मा महाश्रय, सर्वभूतात्म भूतात्मन् नारायण नमोस्तुते। सर्वभूतात्म भूतात्मन् नारायण नमोस्तुते। ओम श्री नारायणाय नमः। इति श्री नारायण हृदय स्तोत्रम्। ओम श्री सांब सदाशिवाय नमः। अथ श्री प्रदोष स्तोत्रम्। ओम सत्यं ब्रवीमि परलोकहितं ब्रवीमि, सारं ब्रवीम्युपनिषद्द्वयं ब्रवीमि। संसारमुल्वणमसारमवाप्य जन्तोः, सारोऽयमीश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे, येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास्, ते जन्म जन्मसु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्तनन्यमनसोऽङ्घ्रिसरोजपूजां, नित्यं प्रबद्धधनधान्यकलत्रपुत्र, सौभाग्यसम्पदधिकास्तैहैव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं, गौरीनिवेश्य कनकाचितरत्नपीठे। नित्यं विधातुममिवाञ्छति शूलपाणौ, देवाः प्रदोषसमये नु भजन्ति सर्वे।
गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च ये त्रैलोक्यनिलयाः सहभूतवर्गाः प्राप्ते प्रदोषशमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः तस्मिन् महेशे विधिने ज्यमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिगृहैर्वयो निन्ये न दानाद्यैः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणं यातु शङ्करं तद्दोषपरिहारार्थं शरणं यातु शङ्करम् ॐ श्री शाम्ब सदाशिवाय नमः इति प्रदोषस्तोत्रम्। ॐ श्री बृहस्पतये नमः। अथ बृहस्पतिर्स्तोत्रम्। ॐ गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः वागीशोधिषणो दीर्घस्मश्रुः पीताम्बरो युवा सुधादृष्टिर्गृहाधीशो गृहपीडापहारकः दयाकरः सौम्यमूर्तिः सुरार्च्यः कुमङ्गलद्युतिः लोकपूज्यो लोकगुरुर्नीतिज्ञो नीतिकारकः तारापतिश्चाङ्गिरसो वेदवेद्यः पितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् आरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः जीवेत् वर्षशतं मर्त्यः पापमनश्यति नश्यति यः पूजयेत् गुरुदिने पीतगन्धाक्षताम्बरैः पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडाशान्तिर्भवेद् गुरोः ब्राह्मणान् भोजयित्वा च पीडाशान्तिर्भवेद् गुरोः ॐ श्री गुरवे नमः इति श्री बृहस्पतिर्स्तोत्रम्। ॐ श्री विष्णवे नमः। अथ नारायण हृदय स्तोत्रम्। ॐ नारायणः परं ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोस्तुते नारायणः परो देवो धाता नारायणः परः नारायणः परो धाता नारायण नमोस्तुते नारायणः परं धाम ध्यानं नारायणः परः नारायण परो धर्मो नारायण नमोस्तुते नारायणः परो देवो विद्या नारायणः परः विश्वं नारायणः साक्षान् नारायण नमोस्तुते नारायणात् विधिर्जातो जातो नारायणाद् भवः जातो नारायणादिन्द्रो नारायण नमोस्तुते रविर्नारायणः तेजः चन्द्रो नारायणो महः वह्निर्नारायणः साक्षात् नारायण नमोस्तुते नारायण उपास्यः स्यात् गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोस्तुते नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं हरिर्नारायणः शुद्धिर्नारायण नमोस्तुते निगमावेदितानन्त कल्याण गुणवारिधे
नारायण नमस्तेस्तु नरकार्णवतारक जन्म मृत्यु जरा व्याधि पारतन्त्र्याधिभिः सदा दोषैर्स्पृष्टरूपाय नारायण नमोऽस्तुते वेदशास्त्रार्थ विज्ञान साध्य भक्तेकगोचर नारायण नमस्तेस्तु मामुद्धर भवार्णवात् नित्यानंद महोदार परात्पर जगतपते नारायण नमस्तेस्तु मोक्ष साम्राज्यदायिने आब्रह्म स्तंभ पर्यंत मखिलात्मा महाश्रय सर्वभूतात्मभूतात्मन् नारायण नमोस्तुते सर्वभूतात्मभूतात्मन् नारायण नमोस्तुते ओम श्री नारायणाय नमः इति श्री नारायण हृदय स्तोत्रम् ओम श्री सांब सदाशिवाय नमः अथ श्री प्रदोष स्तोत्रम् ओम सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्द्वयं ब्रवीमि संसारमुल्वणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्तनन्यमनसोऽङ्घ्रिसरोजपूजाम् नित्यं प्रबद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्तैहैव लोके कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीनिवेश्य कनकाचितरत्नपीठे नित्यं विधातुममिवाञ्छति शूलपाणौ देवाः प्रदोषसमये नु भजन्ति सर्वे गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च ये नेत्रैलोक्यनिलयाः सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः तस्मिन् महेशे विधिने ज्यमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिगृहैर्वयो निन्ये न दानाद्यैः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणं यातु शङ्करम् तद्दोषपरिहारार्थं शरणं यातु शङ्करम् ॐ श्री शाम्ब सदाशिवाय नमः इति प्रदोषस्तोत्रम् ॐ श्री बृहस्पतये नमः अथ बृहस्पतिर्स्तोत्रम् ॐ गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः वागीशोधिषणो दीर्घस्मश्रुः पीताम्बरो युवा सुधादृष्टिर्गृहाधीशो गृहपीडापहारकः दयाकरः सौम्यमूर्तिः सुरार्चः कुमङ्गलद्युतिः लोकपूज्यो लोकगुरुर्नीतिज्ञो नीतिकारकः
तारापतिश्चाङ्गिरसो वेदवेद्यः पितामहः। भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् आरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। जीवेत् वर्षशतं मर्त्यः पापमनश्यति नश्यति। यः पूजयेत् गुरुदिने पीतगन्धाक्षताम्बरैः पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडाशान्तिर्भवेद् गुरोः। ब्राह्मणान् भोजयित्वा च पीडाशान्तिर्भवेद् गुरोः। ॐ श्री गुरवे नमः इति श्री बृहस्पतिर्स्तोत्रम्। ॐ श्री विष्णवे नमः। अथ नारायण हृदय स्तोत्रम्। ॐ नारायणः परं ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तुते। नारायणः परो देवो धाता नारायणः परः नारायणः परो धाता नारायण नमोऽस्तुते। नारायणः परं धाम ध्यानं नारायणः परः नारायण परो धर्मो नारायण नमोऽस्तुते। नारायणः परो देवो विद्या नारायणः परः विश्वं नारायणः साक्षान् नारायण नमोऽस्तुते। नारायणात् विधिर्जातो जातो नारायणाद् भवः जातो नारायणादिन्द्रो नारायण नमोऽस्तुते। रविर्नारायणः तेजः चन्द्रो नारायणो महः वह्निर्नारायणः साक्षात् नारायण नमोऽस्तुते। नारायण उपास्यः स्यात् गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तुते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं हरिर्नारायणः शुद्धिर्नारायण नमोऽस्तुते। निगमावेदितानन्त कल्याण गुणवारिधे नारायण नमस्तेस्तु नरकार्णवतारक। जन्म मृत्यु जरा व्याधि पारतन्त्र्याधिभिः सदा दोषैर्स्पृष्टरूपाय नारायण नमोऽस्तुते। वेदशास्त्रार्थ विज्ञान साध्य भक्तेकगोचर नारायण नमस्तेस्तु मामुद्धर भवार्णवात्। नित्यानंद महोदार परात्पर जगत्पते नारायण नमस्तेस्तु मोक्ष साम्राज्यदायिने। आब्रह्म स्तंभ पर्यंत मखिलात्मा महाश्रय सर्वभूतात्मभूतात्मन् नारायण नमोऽस्तुते। सर्वभूतात्मभूतात्मन् नारायण नमोऽस्तुते। ओम श्री नारायणाय नमः इति श्री नारायण हृदय स्तोत्रम्। ओम श्री सांब सदाशिवाय नमः। अथ श्री प्रदोष स्तोत्रम्। ओम सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्द्वयं ब्रवीमि संसारमुल्वणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास्
ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषशमये परमेश्वरस्य कुर्वन्तनन्यमनसोऽङ्घ्रिसरोजपूजाम् नित्यं प्रबद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्तैहैव लोके कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीनिवेश्य कनकाचितरत्नपीठे नित्यं विधातुममिवाञ्छति शूलपाणौ देवाः प्रदोषसमये नु भजन्ति सर्वे गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च ये त्रैलोक्यनिलयाः सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष ते तनयः पूर्वजन्मनि ब्राह्मणोत्तमः प्रतिगृहैर्वयो निन्ये न दानाद्यैः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणं यातु शङ्करम् तद्दोषपरिहारार्थं शरणं यातु शङ्करम् ॐ श्री शाम्ब सदाशिवाय नमः इति प्रदोषस्तोत्रम्। ॐ श्री बृहस्पतये नमः। अथ बृहस्पतिर्स्तोत्रम्। ॐ गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः वागीशोधिषणो दीर्घस्मश्रुः पीताम्बरो युवा सुधादृष्टिर्गृहाधीशो गृहपीडापहारकः दयाकरः सौम्यमूर्तिः सुरार्चः कुमङ्गलद्युतिः लोकपूज्यो लोकगुरुर्नीतिज्ञो नीतिकारकः तारापतिश्चाङ्गिरसो वेदवेद्यः पितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् आरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः जीवेत् वर्षशतं मर्त्यः पापमनश्यति नश्यति यः पूजयेत् गुरुदिने पीतगन्धाक्षताम्बरैः पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडाशान्तिर्भवेद् गुरोः ब्राह्मणान् भोजयित्वा च पीडाशान्तिर्भवेद् गुरोः। ॐ श्री गुरवे नमः इति श्री बृहस्पतिर्स्तोत्रम्। ॐ श्री विष्णवे नमः। अथ नारायण हृदयस्तोत्रम्। ॐ नारायणः परं ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तुते नारायणः परो देवो धाता नारायणः परः नारायणः परो धाता नारायण नमोऽस्तुते नारायणः परं धाम ध्यानं नारायणः परः नारायण परो धर्मो नारायण नमोऽस्तुते नारायणः परो देवो विद्या नारायणः परः विश्वं नारायणः साक्षान् नारायण नमोऽस्तुते नारायणात् विधिर्जातो
जातो नारायणाद्भवः जातो नारायणादिन्द्रो नारायण नमोऽस्तु ते। रविर्नारायणः तेजः चन्द्रो नारायणो महः वह्निर्नारायणः साक्षात् नारायण नमोऽस्तु ते। नारायण उपास्यः स्यात् गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तु ते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं हरिर्नारायणः शुद्धिर्नारायण नमोऽस्तु ते। निगमावेदितानन्त कल्याण गुणवारिधे नारायण नमस्तेस्तु नरकार्णवतारक। जन्म मृत्यु जरा व्याधि पारतन्त्र्याधिभिः सदा दोषैर्स्पृष्टरूपाय नारायण नमोऽस्तु ते। वेदशास्त्रार्थ विज्ञान साध्य भक्तेकगोचर नारायण नमस्तेस्तु मामुद्धर भवार्णवात्। नित्यानंद महोदार परात्पर जगतपते नारायण नमस्तेस्तु मोक्ष साम्राज्यदायिने। आब्रह्म स्तंभ पर्यंत मखिलात्मा महाश्रय सर्वभूतात्म भूतात्मन् नारायण नमोऽस्तु ते। सर्वभूतात्म भूतात्मन् नारायण नमोऽस्तु ते। ओम श्री नारायणाय नमः इति श्री नारायण हृदय स्तोत्रम्। ओम श्री सांब सदाशिवाय नमः। अथ श्री प्रदोष स्तोत्रम्। ओम सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्द्वयं ब्रवीमि संसारमुल्वणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरादरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्तनन्यमनसोऽङ्घ्रिसरोजपूजां नित्यं प्रबद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्तैहैव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीनिवेश्य कनकाचितरत्नपीठे नित्यं विधातुममिवाञ्छति शूलपाणौ। देवाः प्रदोषसमये नु भजन्ति सर्वे गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च। ये नेत्रैलोक्यनिलयाः सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः। अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः। तस्मिन् महेशे विधिने ज्यमाने सर्वे प्रसीदन्ति सुराधिनाथाः। एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिगृहैर्वयो निन्ये न दानाद्यैः सुकर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणं यातु शङ्करम्।
तद्दोषपरिहारार्थं शरणं यातु शङ्करम्। ॐ श्री शाम्ब सदाशिवाय नमः इति प्रदोषस्तोत्रम्। ॐ श्री बृहस्पतये नमः। अथ बृहस्पतिर्स्तोत्रम्। ॐ गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः वागीशोधिषणो दीर्घस्मश्रुः पीताम्बरो युवा सुधादृष्टिर्गृहाधीशो गृहपीडापहारकः दयाकरः सौम्यमूर्तिः सुरार्च्यः कुमङ्गलद्युतिः लोकपूज्यो लोकगुरुर्नीतिज्ञो नीतिकारकः तारापतिश्चाङ्गिरसो वेदवेद्यः पितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् आरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः जीवेत् वर्षशतं मर्त्यः पापमनश्यति नश्यति यः पूजयेत् गुरुदिने पीतगन्धाक्षताम्बरैः पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडाशान्तिर्भवेद् गुरोः ब्राह्मणान् भोजयित्वा च पीडाशान्तिर्भवेद् गुरोः। ॐ श्री गुरवे नमः इति श्री बृहस्पतिर्स्तोत्रम्। ॐ श्री विष्णवे नमः। अथ नारायण हृदय स्तोत्रम्। ॐ नारायणः परं ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोस्तुते नारायणः परो देवो धाता नारायणः परः नारायणः परो धाता नारायण नमोस्तुते नारायणः परं धाम ध्यानं नारायणः परः नारायण परो धर्मो नारायण नमोस्तुते नारायणः परो देवो विद्या नारायणः परः विश्वं नारायणः साक्षान् नारायण नमोस्तुते नारायणात् विधिर्जातो जातो नारायणाद् भवः जातो नारायणादिन्द्रो नारायण नमोस्तुते रविर्नारायणः तेजः चन्द्रो नारायणो महः वह्निर्नारायणः साक्षात् नारायण नमोस्तुते नारायण उपास्यः स्यात् गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोस्तुते नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं हरिर्नारायणः शुद्धिर्नारायण नमोस्तुते निगमावेदितानन्त कल्याण गुणवारिधे नारायण नमस्तेस्तु नरकार्णवतारक जन्म मृत्यु जरा व्याधि पारतन्त्र्याधिभिः सदा दोषैर्स्पृष्टरूपाय नारायण नमोस्तुते वेदशास्त्रार्थ विज्ञान साध्य भक्तेकगोचर नारायण नमस्तेस्तु मामुद्धर भवार्णवात् नित्यानंद महोदार परात्पर जगतपते नारायण नमस्तेस्तु मोक्ष साम्राज्यदायिने आब्रह्म स्तंभ पर्यंत मखिलात्मा महाश्रय सर्वभूतात्मभूतात्मन् नारायण नमोस्तुते सर्वभूतात्मभूतात्मन् नारायण नमोस्तुते ओम श्री नारायणाय नमः इति श्री नारायण हृदय स्तोत्रम्।
ॐ श्री सांब सदाशिवाय नमः। अथ श्री प्रदोषस्तोत्रम्। ॐ सत्यं ब्रवीमि परलोकहितं ब्रवीमि, सारं ब्रवीम्युपनिषद्द्वयं ब्रवीमि, संसारमुल्वणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे, येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास्, ते जन्म जन्मसु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्तनन्यमनसोऽङ्घ्रिसरोजपूजां, नित्यं प्रबद्धधनधान्यकलत्रपुत्र, सौभाग्यसम्पदधिकास्तैहैव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं, गौरीनिवेश्य कनकाचितरत्नपीठे। नित्यं विधातुममिवाञ्छति शूलपाणौ, देवाः प्रदोषसमये नु भजन्ति सर्वे। गन्धर्वयक्षपतगोरगसिद्धसाध्य, विद्याधरामरवराप्सरसां गणाश्च। ये नेत्रैलोक्यनिलयाः सहभूतवर्गाः, प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः। अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः। तस्मिन् महेशे विधिने ज्यमाने, सर्वे प्रसीदन्ति सुराधिनाथाः। एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः, प्रतिगृहैर्वयो निन्ये न दानाद्यैः सुकर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी, तद्दोषपरिहारार्थं शरणं यातु शङ्करं। तद्दोषपरिहारार्थं शरणं यातु शङ्करम्। ॐ श्री शाम्ब सदाशिवाय नमः इति प्रदोषस्तोत्रम्। ॐ श्री बृहस्पतये नमः। अथ बृहस्पतिर्स्तोत्रम्। ॐ गुरुर्बृहस्पतिर्जीवः, सुराचार्यो विदाम्बरः, वागीशोधिषणो दीर्घस्मश्रुः पीताम्बरो युवा। सुधादृष्टिर्गृहाधीशो गृहपीडापहारकः, दयाकरः सौम्यमूर्तिः, सुरार्च्यः कुमङ्गलद्युतिः। लोकपूज्यो लोकगुरुर्नीतिज्ञो नीतिकारकः, तारापतिश्चाङ्गिरसो वेदवेद्यः पितामहः। भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत्, आरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। जीवेत् वर्षशतं मर्त्यः, पापमनश्यति नश्यति। यः पूजयेत् गुरुदिने पीतगन्धाक्षताम्बरैः, पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं, ब्राह्मणान् भोजयित्वा च पीडाशान्तिर्भवेद् गुरोः। ब्राह्मणान् भोजयित्वा च पीडाशान्तिर्भवेद् गुरोः। ॐ श्री गुरवे नमः इति श्री बृहस्पतिर्स्तोत्रम्। ॐ श्री विष्णवे नमः। अथ नारायण हृदय स्तोत्रम्।
ॐ नारायणः परं ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तु ते नारायणः परो देवो धाता नारायणः परः नारायणः परो धाता नारायण नमोऽस्तु ते नारायणः परं धाम ध्यानं नारायणः परः नारायण परो धर्मो नारायण नमोऽस्तु ते नारायणः परो देवो विद्या नारायणः परः विश्वं नारायणः साक्षान् नारायण नमोऽस्तु ते नारायणात् विधिर्जातो जातो नारायणाद् भवः जातो नारायणादिन्द्रो नारायण नमोऽस्तु ते रविर्नारायणः तेजः चन्द्रो नारायणो महः वह्निर्नारायणः साक्षात् नारायण नमोऽस्तु ते नारायण उपास्यः स्यात् गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तु ते नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं हरिर्नारायणः शुद्धिर्नारायण नमोऽस्तु ते निगमावेदितानन्त कल्याण गुणवारिधे नारायण नमस्तेस्तु नरकार्णवतारक जन्म मृत्यु जरा व्याधि पारतन्त्र्याधिभिः सदा दोषैर्स्पृष्टरूपाय नारायण नमोऽस्तु ते वेदशास्त्रार्थ विज्ञान साध्य भक्तेकगोचर नारायण नमस्तेस्तु मामुद्धर भवार्णवात् नित्यानंद महोदार परात्पर जगत्पते नारायण नमस्तेस्तु मोक्ष साम्राज्यदायिने आब्रह्म स्तंभ पर्यंत मखिलात्मा महाश्रय सर्वभूतात्मभूतात्मन् नारायण नमोऽस्तु ते सर्वभूतात्मभूतात्मन् नारायण नमोऽस्तु ते ओम श्री नारायणाय नमः इति श्री नारायण हृदय स्तोत्रम् ओम श्री सांब सदाशिवाय नमः अथ श्री प्रदोष स्तोत्रम् ओम सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्द्वयं ब्रवीमि संसारमुल्वणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरादरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्तनन्यमनसोऽङ्घ्रिसरोजपूजां नित्यं प्रबद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्तैहैव लोके कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीनिवेश्य कनकाचितरत्नपीठे नित्यं विधातुममिवाञ्छति शूलपाणौ देवाः प्रदोषसमये नु भजन्ति सर्वे गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च ये नेत्रैलोक्यनिलयाः सहभूतवर्गाः
प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः तस्मिन् महेशे विधिने ज्यमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिगृहैर्वयो निन्ये न दानाद्यैः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणं यातु शङ्करम् तद्दोषपरिहारार्थं शरणं यातु शङ्करम् ॐ श्री शाम्ब सदाशिवाय नमः इति प्रदोषस्तोत्रम्।